नमस्कारः। वार्तावली कार्यक्रमस्य तृतीयप्रभागीये एतस्मिन् संवादक्रमे अद्य विशिष्टसंवादाय अस्माभिः सह समुपस्थितः अस्ति संस्कृतविद्वान् प्रसिद्धः संस्कृतकविः साहित्याचार्यः प्रोफेसर भागीरथी नंद महोदयः। नमस्कारः महोदय। नमो नमः। वार्तावली कार्यक्रमे भवतां साहित्यमयं स्वागतं समाचरामि। अनुगृहीतोऽस्मि। महोदय, आधुनिकसंस्कृतविद्वत्सु अन्यतमः संस्कृतक्षेत्रे साहित्यक्षेत्रे विशेषतः लब्धप्रतिष्ठः भवान्। संस्कृतक्षेत्रे संस्कृतमध्येतुं वा विशेषतः साहित्यमध्येतुं भवान् कथं रुचिमान् सञ्जातः? मम पितामहः मम पिता इति उभौ महान्तौ संस्कृतज्ञौ आस्ताम्। अहं यदा जातः ततः परं पितामहस्य सकाशे उपविश्य सुप्त्वा इति एवं प्रकारेण अहं संस्कृतस्य संस्कारं तेभ्यः गृहीतवान्। सः कालान्तरे संस्कारः फलीभूतः यादृशीं परिणतिं गतः सः सम्प्रति भवतामेव पुरस्तात्। अस्तु, बहु शोभनं। महोदय, साहित्यविषयस्य विशेषज्ञः भवान्। प्रायः 30 वर्षेभ्यः संस्कृतसाहित्यं पाठयति। साहित्यं पाठयितुं पठितुं च तेषाम् अवधानयोग्यानां सर्वाधिकमहत्त्वपूर्णानां विधीनां विषये भवान् किं चिन्तयति? साहित्ये प्रयुक्ताः शब्दाः अभ्यन्तरे कमपि अर्थविशेषं क्रोडीकृत्य एव प्रयुक्ताः भवन्ति। अतः तेषामेव अर्थानां तेभ्यः शब्देभ्यः आकलनं केवलम् अत्यन्तं कौशलेन कारयितुं शक्यते। कथम्? अस्माकं समासाः सन्धयः एवं काले एव प्रयुक्ताः शब्दाः तेषामेव वस्तुतः विशेषतः अध्ययनं भवेत्। अध्यापकः यदा अध्यापयति तदानीं तस्य मनसि इदमेव अवश्यम् आगच्छेत् यत् कविना प्रयुक्तः अयं शब्दः अवश्यमेव विशिष्टं अर्थान्तरं प्रस्तौति। तदर्थम् अस्माकं दण्डान्वयविधिः, खण्डान्वयविधिः एवं च व्याख्याविधिः, पुनः व्याख्यायाः व्यासविधिः इति अनेके विधयः वर्तन्ते। साहित्ये प्रयुक्ताः शब्दाः केवलम् एकस्मै अर्थाय एव प्रयुक्ताः न भवन्ति, प्रत्युत अनेके अर्थाः एकस्मादेव शब्दात् परापतन्ति। तेषामेव अर्थानाम् अवबोधनाय यतेत साहित्यस्य अध्यापकः, तानेव अर्थान् बोद्धुं यतेत साहित्यस्य छात्रः। महोदय, तावत् साहित्यं समाजस्य दर्पणमिति लोकोक्तिः प्रसिद्धा अस्ति। आम् आम्। भारतीयसमाजे संस्कृतसाहित्यं विशेषतः संस्कृतसाहित्यनामकं दर्पणं कथं भारतस्य उत्कर्षाय योगदानं कर्तुम् अर्हति? अस्माकं संस्कृतस्य यत् साहित्यम् आवेदात् आरभते तदानीमपि समाजः आसीत्। तत्रापि सामाजिकाः विषयाः उपस्थापिताः। अनन्तरं कालिदासादयः, नैषधकार श्रीहर्षादयः इति एवं परस्तात् आगताः कवयः समाजं नाम लोकम् उपस्थापितवन्तः स्वस्वकाव्येषु। इदानीमपि संस्कृतस्य कवयः, संस्कृतस्य साहित्यिकाः प्रत्यग्रं विषयम् आधृत्य काव्यानि रचयन्ति। यथा विभाजनविभीषिकाम् आधृत्य अहं स्वकीयम् एकं पद्यम् इदानीं श्रावयितुम् इच्छामि। अवश्यं। सुता परिणया हृते कनककङ्कणे दर्शयन् शुतस्य लघुकन्दुकं करतले परामृश्य च पिता विलपति व्रणाङ्किततनूर्विदीर्णो सुतो विभाजन विभीषिका
क्षतविवर्धिका साम्प्रतम्। बहु शोभनं। सामाजिकपरिदृश्यं प्रदर्शयितुं जनजागरणार्थं च संस्कृतकवीनां च अनेकेषां विषयाणां कवीनां च महद् योगदानम् अस्ति। अत्र एतेनैव सम्बद्धः मम अग्रिमः प्रश्नः आसीत् यत् भवान् अपि संस्कृतकविः, तर्हि भारतीयम् आधुनिकं समाजं परिस्थितिं वा भवान् कथं वर्णयति? पश्यन्तु, अस्माकं ये आधुनिकाः कवयः, लेनिन् इति नेतारम् आधृत्य अस्माकं रेवाप्रसाद द्विवेदी महोदयाः, तेपि स्वातन्त्र्यसम्भवम् इति महाकाव्ये तात्कालिकं विषयम् आधृत्य तात्कालिकं सामाजिकं परिदृश्य, नाम ह्यः किमपि समाजे अभवत् आचार्य राधावल्लभ त्रिपाठी महोदयैः इदानीमेव सद्यः महाकाव्यं प्रकाशितं, नाम यस्य महाकाव्यस्य वस्तु भवति तमिल्नाडुप्रदेशस्य किमपि तात्कालिकम् आधुनिकं विशिष्टं वस्तु, सौभाग्यनूपुरमिति महाकाव्यं। भाषा माध्यममात्रं, भाषा साधनमात्रं भवति। यदि कश्चन वदति यत् संस्कृते किमपि न भवति, तर्हि अस्य संस्कृतस्य भाषात्वं कथम्? अर्थात् संस्कृतं भाषान्तराणि इव एका भाषा, यया भाषया सम्प्रत्यपि अन्याभिः भाषाभिः यादृशं साहित्यं विरच्यते, संस्कृतेपि तादृशं साहित्यम् इदानीं प्रत्यग्रं विरच्यते इति मे मतिः। उदीयमानं भारतम् उत भारतस्य उत्कर्षार्थं भारतं कथम् उत्कर्षतां प्राप्नोति, एतस्मिन् विषये अपि कविता स्यात् तर्हि श्रोतुम् इच्छामि। भारतस्य उदयं संयोजयन् अहम् एकं पद्यं यद् रचितवान् तदेव श्रावयामि। अम्भोधे स्थलमज्जिता हिमगिरेः शृङ्गे निषन्ना वयं मुक्ताकाश विहारबुद्धिशबलाः पातालविष्टा वयं नानाकौशलतो रिमर्दन पराण्यस्त्राहितास्मो वयम्। अस्तु, बहु शोभनं। संस्कृत संगीत इति विधाद्वये अपि भवतः अत्र विशेषज्ञता दृश्यते। महोदय, संस्कृत साहित्यं पठद्भ्यः छात्रेभ्यः भवतः अन्ते कः सन्देशः भविष्यति, महत्त्वपूर्णः सन्देशः? वस्तुतः अस्माभिः सर्वैः इदं ज्ञायते, छात्राणाम् अध्ययनं तपः। छात्राः अध्ययनं कुर्युः। छात्राः नाम छात्रस्य लक्षणं भवति अध्ययनत्वं छात्रत्वं। केवलं शब्दज्ञानेन, केवलं अर्थानां महारम्भेण अस्माकं साहित्यछात्राः भवितुं न शक्नुवन्ति। तत्र साहित्यम् अस्माकं कृते शिक्षयति औदार्यं। यदि अस्माकम् आत्मनः औदार्यं नास्ति, यदि विशदीभूत मुकुरवत् अस्माकं मनः न भवति, तर्हि तत्र न शब्दाः प्रविशन्ति न च अर्थाः प्रविशन्ति, ततश्च जायमानः आनन्दः न प्रादुर्भविष्यति। अतः साहित्यछात्राणां कृते विशेषतः इदमेव ज्ञेयं भवति यत् सर्वं परित्यज्य केवलं काव्यात् लब्धम् आनन्दं प्राप्तुं शब्दज्ञानम् अर्थज्ञानं पुनश्च तत्र तत्र प्रयुक्तस्य शब्दस्य यः विशिष्टः अर्थः भवति तस्य ज्ञानम् इति एवं भूतानि अनेकानि उपादानानि आधृत्य यदा साहित्यछात्रः उपतिष्ठते, तर्हि तस्य साहित्य उत्कर्षः साहित्यज्ञानं च अवश्यमेव परिवर्धिष्यते, नात्र संशयः। अस्तु महोदय, परम् एतदर्थं छात्राणां परिश्रमः तु आवश्यकः अस्ति एव, तादृशानां भवादृशानाम् आचार्याणाम् अपि महती आवश्यकता अस्ति महोदय। अत्र वार्तावलीकार्यक्रमाय भवता समयः प्रदत्तः, एतदर्थं भवते भूरिशः धन्यवादः महोदय। नमस्कारः। धन्यवादः। नमो नमः। नमस्ते महोदय।